श्री आंजनेय सहस्रनाम स्तोत्रम अस्य श्री हनुमान सहस्रनाम स्तोत्र महामंत्रस्य श्री रामचंद्र ऋषिः अनुष्टुप् छंदः श्री हनुमान महारुद्रो देवतां ह्रीं श्रीं ॐ हं हं बीजं श्रीं इति शक्तिः किलि किल बुबुकारेण इति कीलकं लङ्काविद्वांसनीतिकवचं मम सर्वोपत्रवशान्त्यर्थे मम सर्वकार्यसिद्ध्या ते जपे विनियोगः ध्यानं प्रतप्तस्वर्णवर्णाभं संवृत्तारुणलोचनं सुग्रीवादियुतं ध्यायेत् पीताम्बरसमावृतम् गोष्पदीकृतवाराशिं पुच्छमस्ताकमीश्वरं ज्ञानमुद्रां च विप्राणं सर्वालङ्कारभूषितं वामहस्तसमाकृष्टदशास्याननमण्डलम् उद्यदक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत् स्तोत्रं हनुमान् श्रीप्रदो वायुपुत्रो रुद्रो नयोज्वरः अमृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणाकारो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी शोकनाशन शिव शर्व पर पिंगकेशंगरोम्य पिंग सनातन अनादिर्भगवान्द्यो विश्वेतुर्श्रय आरोग्यकर्ताशो विश्वे विश्वनाथो तो हरीश्वर भर्गो राो राण प्रकृतीश्वर विश्व विश्वमूर्ति विश्वकारोत विश्वपह विश्वात्वरो विश्वचे ेष्ठो विश्वगम्यो विश्वज्ञेयः कलाधरः प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो वेद्यो वनेचरः बालो वृद्धो युवाप्तत्वं तत्त्वगम्यः सकाह्यजः अञ्जनासु नुरख्याग्रो ग्रामस्यान्तो दरादरः भूर्वः स्वर्महर्लोको जनो लोकस्तपो व्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः शिवधर्मप्रतिष्ठाता रामेष्ठः फल्गुणप्रियः गोष्पदे कृतवारेशः पूर्णकामो दरापतिः रक्षो घ्नः पुण्डरे काचः शरणागतवत्सलः जानकी प्राणदाता च रक्षः प्राणापहारकः हा, पूर्णः सत्यः पीतवासा दिवाकर समप्रभः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः अच्छग्नो रामदूतश्च शाकिनी जीविताहरः बुबुकार हताराति गर्भ बुबु कार हतागर्भपर्वतमर्दन हेतु, हेतु प्राशुच्च विश्वकर्ता जगद्गु जगन्नाथों जगन्नेता जगदीशो जनेश्वर जनेशर जगत्श्रिथो हरी श्रीशो गुड़डसमसक पार्थजो वायुपुत्र सीतपुच्च्चो मित प्रभ ब्रह्मपुच्च पर्रह्म पुच्छो राष्ट्रक सुग्रीवादीयु तो, ज्ञानी वानों वनरेश्वर कलपस्थ चजीवी प्रसन्नश्चा शिवः सन्मतिः सद्गतिर्भुक्तिमुक्तिदः कीर्तिदायकः कीर्तिः कीर्तिप्रदस्यैव समुद्रः श्रीप्रदः शिवः उदरिक्रमणो देवः संसारभयनाशनः बालिबन्धनकृद्धिष्वजेता विश्वप्रतिष्ठितः लङ्कारिः कालपुरुषो लङ्केशगृहवञ्चनः भूता वासुदेवो वासु स्त्रीभुवनेश्वरः श्रीरामः रूपः कृष्णस्तु लङ्काप्रसादभञ्जनः कृष्णः कुछन, कृष्णास्तुतः शान्तिः शान्तिलो विश्वभावनः विश्वभोक्तात्मारज्ञो ब्रह्मचारी जितेन्द्रियः उद्वग्रो माली लङ्गुलाहतराक्षसः समीरतनुजो वीरो वीरमारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तेः पुण्यकीर्तिर्जगत्पावनपावनः देवेशो मितरो मात रामभक्तविदायकः ध्यात्या ध्येयो जगत्साक्षी चेताचैतन्यविग्रहः ज्ञानदः प्रणादः प्राणो जगत्प्राणासमीरणः विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धितः सिद्धः सिद्धाश्रयः सिद्धा कालः कालभक्षकपूजितः का लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्रे नेत्रश्च कपिलः कपिशः पुण्यरात्रिर्द्वादशाशराशिखः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणाप्राणदाता च सीता जीवनहेतुकः रामध्यायी हृषिकेशो विष्णुभुक् भक्तो बलि देवा हृदर्पः होता दाता कर्ता जगत्प्रभुः नगरग्रामपालश्च शब्दो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमां सदुराराध्यस्तपः साध्यो महेश्वरः ज जानकी घनशोकोत्थता पर् पहर्ता पराशरः वाग्मयः सदस्रद्रूपः कारणं प्रकृते परः भाग्यदो निर्मलो नेता पुच्छलङ्काविदा पुच्छबद्धो यातु दानो यातुदानारि पुप्रियः छायापहारी भूतेशो लोकेशः सद्गतिप्रदः प्लवङ्गमेश्वरः क्रोधः क्रोधसंरक्तलोचनः क्रोधहर्ता तापहर्ता भक्ताभयवरप्रदः भक्तानुकम्पी विश्वेशः पुरुहूतः पुरन्दरः अग्रिव्यर्विभावसुर्भास्वान् यमो निरुतिरेव च वरुणो वायुगतिमान् वायुः कुबेर ईश्वरः रविच्छन्द्रः कुजः सौम्यो गुरुः काव्यः शनेश्चरः राहुकेतुर्मरुद्धात् दाता हर्ता समीरजः मशकीकृतदेवारिदैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरतिपदाम्बोजः सेतुबन्धविशारदः स्वाहा स्वदा कव्यं हव्यवाह हव्यवाहप्रकाशकः स्वप्रकाशो महावीरो मधुरोमितविक्रमः उङ्गि नेडी न गाद्यमान् सद्गतिः पुरुषोत्तमः जगतात्मा जगद्दोन्निर् जगद्दन्तो ह्यनन्तरः विपात्मा महान् निष्कलङ्कोतमहान्महादहङ्कृतिः कम्बायुः पृथ्वीं चापो बहिर्द्रिक काल एकलः क्षेत्रज्ञः क्षेत्रपालाश्च पल्वलीकृतसागरः हिरण्मयः पुरान् पुराणश्च केचरो भूचरो मनुः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेदभुद्गीतो वेदाङ्गो वेदपारकः प्रतिग्रामस्थितः सद्यः स्फूर्तिदाता गुणाकरः नक्षत्रमाली भूतात्मा सुरभिः कल्पपादपः चिन्तामणे चिन्तामणिर्गुणानिधिः प्रजाद्वार मनुत्तमः पुण्यश्लोकः पुरा रातिः मतिमान् शर्वरीपतिः किल्किलारावसन्त्रस्तभूतपे प्रेतपिशाचकः ऋणत्रयहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान् अपस्मारहरः स्मर्ता श्रुतिगीता स्मृतिर्मनुः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः नादुरूपं परं ब्रह्म ब्रह्म पुरातनः एको नेको जनः शुक्लः स्वयं च ज्योतिरनाकुलः ज्योतिर्ज्योतिरणादिश्च सात्विको राजसत्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणश्रयो गुणमायो बृहत्कायो बृहद्यशाः बृहत् बृहत्पादो बृहन्मूर्धा बृहस्तवनः बृहत्कन्नो बृहस् नासो बृहत्तनुः बृहद्गलो बृहत्कायो बृहत्पृच्छो बृहत्करः बृहद्गतिर्बृहत्सेवो बृहल्लोकफलप्रदः बृहद्भक्तिर्बृहच्छान्तफलदो बृहदीश्वरः बृहद् लोकनुतो द्रष्टा विद्यादाता जगतुरुः देवाचार्यः सत्यवादीब्रह्मवादीकलाधरः सप्तपातालगामी च मलयाचलसंशयः उत्तराशास्तितः शीशो दिव्यय दिव्ययौषधवशः कलः शाकामृगः कपीन्द्रोतपुराणः प्राणचञ्चुरः चतुरो ब्राह्मणो योगी योगिगम्यः परोवरः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः अपराजितो जितार्यतिः ईशता गोपालो गोपतिर्योध्वा कलिः स्वालः परात्परः मनोवेगो सदा योगी संसारभयनाशनः तत्त्वदाता तत्त्वज्ञ स्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्ययुक्तो भक्तकारो जगद्रथः प्रलयो मितमायाश्च मायातीतो विमत्सरः माया मायानिर्मितविष्टपः माया मायाश्रयश्च निर् निर्लेपो माया निर्वि तर् तर... निर्... सुखी सुखं सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सत्यसन्धः शरभः कलिपावनः रसो रसज्ञः सन्मानो रूपं चक्षुः श्रुतिरवः नानं गन्धः स्पर्शनं च स्पर्शो हिङ्कारमागनगः नेति नेति इति गम्यश्च वैकुण्ठभजनप्रियः गिरिशो गिरिजाकान्तो दुर्वासाः कवि कविरङ्गिराः भुर्गुर्वसिष्ठश्छश्छवनो नारदस्तुम्बुरुहरः विश्वचेत्रं विश्वबीजं विश्वनेत्रं च विश्वपः याजको याजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिः क्षमा तन्त्रा मन्त्रो मन्त्रहितासुरः राजेन्द्रो भूपतिरूढो मादीसंसारसारथिः नि ह संपूर्ण कामश भक्त काम दुगुतम गणप केशवो भ्राता पिता सहस्रमूर्द सहस्रा सहस्रार सहस्रपा कामजित कामदहन काम काम्य फलप्रद मुद्रोपी रक्षो हरो हल नख द्रष्टाधो विष्णुभक्तौ भक्ता भयप्रदः दर्पः दर्पदो द्रष्टां शतमूर्तिरमूर्तिमान् महानिधिर्महाभागो महाभागोर्महादुविः महाकारो महा महायोगी महातेजा महाद्युतिः महाकर्मा महानन्दो महामन्त्रो महामतिः महाशमो महोदारो महादेवात्मको विभुः

चित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुरादारो नवद्वारनिकेतनः नरनारायणस्तुल्यो नवनाथमहेश्वरः मेखली कवचि कट्कीब्राजिष्णुर्जिष्णुसारथिः बहुयोज न वस्थीर्न पुच्छः तासुरः दुष्टहन्ता नियमिता पिशाचक्र हशातनः बालग्रहविनाशी च धर्मनेता कृपाकरः उग्रकृत्यश्चोग्रवेण उग्रनेत्रः शतक्रतुः शतमन्युस्तुतः स्तु स्तुत्यः स्तुतिः स्तोतामहाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशनः रक्षोग्रिधावो ब्रह्मेशः श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारणः मेघजीवनहेतुश्च मेघश्यामः परात्मकः समीरतनयो दाता तत्त्वविद्याविशारदः अमोघोमोघवृष्टिश्चाभीष्टदोनिष्टनाशः अर्थो तापहारी च समर्थो रामसेवकः अर्थीधन्यसुररातिः पुण्डरी

सर्वकर्मा प्लवङ्गमः नखधारितरच नखयुद्धविशारदः कुशलः सुदनः शेषो वासुकिस्तक्षकस्तथा स्वर्णवर्णो बलाढ्यश्च पुरुचेतागननाशनः कैवल्यदीपः कैवल्यो गरुडः पन्नगोगुरुः क्लीक्ली रावहतारातिगर्वः पर्वतभेदनः वज्राङ्गो वज्रभक्तश्च भक्तवज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामालीचभास्करः प्रौढप्रतापस्तनो भक्ततापनि वारकः शरणं जीवनं भोक्ता नाना चेष्टोत चञ्चलः स्वस्थस्त्वस्वास्थ्यः दुःखशातनः पवनात्मजः पवनः पावनः कान्तो भक्ताङ्गः सहनो बलः मेघनादरिपुर्मेघनाथसंहतराक्षसः छरो छरो मिनीतात्मा वानरेशः सताङ्गतिः श्रीकण्ठः श्रीतिकण्ठश्च सहायः सहनायकः अस्थूलस्वर्ननु भगो देवसंस्कृतिनाशनः देवसंस्मृतिनाशनः अध्यात्मविद्यासारश्चाप्यध्यात्मकुशलः सुधि अकल्मषः सत्यदः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यसत्यपराक्रमः अञ्जना प्राणलिङ्गं च वायुवंशोद्भवः श्रुतिः भद्ररूपो रुद्ररूपः मैनाकवन्दितः सूक्ष्मदर्शनो विजयोजयः क्रान्तिदिग्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा ह्यस्वनासो वृकोदरः लम्बोष्टः कुण्डली चित्रमाले योगविदाम्बरः विपश्चित् कविरानन्दविग्रहो नल्पनाशनः फल्गुनीसूनुरव्याकृ योगात्मा योगतत्परः योगविद्योगकर्ता च योगयोनेर्दिगम्बरः अकारादीक्षकारान्तवर्णानिर्मितविग्रह उलुकलमूकः सिद्धसंस्तुतः परमेश्वरः श्लिष्टजङ्गः श्लिष्टजानुः श्लिष्टपाणिः शिकादरः you <laughs> सुशर्मामितधर्मा च नारायणपरायणः जिष्णुर्बविष्णुर् रोचिष्णुर्ग्रसिष्णुर्स्तानुरेव च हरिरुद्रानुकृद्धक्षकम्पनो भूमिकम्पनः गुणप्रवाह सूत्रात्मा वीतरागः स्तुतिप्रियः नागकन्याभयध्वंसि कृतपूर्णः कपालभृत अनुकूलो क्षयोपायो न वेदपारगः अक्षरः पुरुषो लोकनाथश्रयक्षः प्रभुदृढः अष्टाङ्गयोगफलभूः सत्यसन्धः श्मशानस्थानलयः प्रेतविद्रावनक्षमः पञ्चाक्षरपरः पञ्चमातृको रञ्जनो ध्वजः योगिनी वृन्दवृन्दश्री शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारी इन्द्रियवृतदण्डो दशात्मकः अप्रपञ्चः सदाचारः शूरसेनो विदारकः बुद्धः प्रमोद आनन्दः सप्तचिह्नपतिर्द्रः नवद्वारा पुराधारः प्रत्यग्रः सामगायनः ष्चक्रधामा सर्ववश्यकरः शक्ति शक्तिरणन्तोऽनन्तमङ्गलः अष्टमूर्तिधरो नेता विरूपः स्वरसुन्दरः सुन्दरः महाकेतु सत्यकेतुर्महारथः महा नन्दीप्रियः स्वतन्त्रश्च मेखली डमरुप्रियः लोहिताङ्गः समि ध्वंहिः षड् ऋतुः ईश्वरः फलभृक्फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोर्तदः पञ्चविंशतितत्त्वज्ञ स्थारको ब्रह्मतत्परः त्रिमार्गवसतिर्भीमः सर्वदुष्टनिबर्हणः ऊर्जस्वामी जलस्वामी शूलिमालिनिशाकरः रक्ताम्बरधरो रक्तो रक्तमाल्याविभूषणः वनमाली शुभांगश्च श्वेतः श्वेताम्बरो युवा जयो जेयपरिवारः सहस्रवदनः कविः शाकिनी डाकिनी क्षरक्षोभूतप्रवञ्चनः सद्यो जातः कामगतिज्ञानमूर्तिर्यशस्करः शम्भुतेजाः सर्वभौमो विष्णुभक्तः प्लवङ्गमः चतुर्नवतिमन्त्रज्ञः पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदा श्रीमानङ्ग प्रियवर्तनः स्मृतिबीजं सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवारः श्रीभूरुगुश्च कामदृक् सदा गतिर्मातरिस्वा रामपदाब्ज षट्पदः नीलप्रियो नीलवर्णो प्रियः सुख्यत् रामदूतो लोकबन्धुरन्तरात्मा मनोरमः श्रीरामध्यानकृधीरः सदा किं पुरुषोत्स्तुतः रामकार्यान्तरङ्गश्च शुद्धीर्गतिरणमयः पुण्यश्लोकः परानन्दः పరేష ప్రియసారథిలోవామీ ముక్తిదాత మహాబల మహావీర

जपतां नास्ति वैरिकृतं वयं त्रिकालपटनादस्य सिद्धिः स्यात् करसंस्थिता ब्राह्मे मुहूर्ते चोताय प्रत्यहं यः पटे न एहिहिकामुष्मिकान् सोऽपि लभते नात्र संशयः सङ्गामे सन्निविष्टानां वैरिविद्रावनं भवेत् ज्वरापस्मारशमनं गुल्मादिव्याधिवारणं साम्राज्यसुखसम्पत्तिदायकं जपतां नृणां य इदं पठेत् पठते नित्यं पाठयित्वा समाहितः सर्वान् कामान् आप्नोति वायुपुत्रप्रसादतः इति सहस्रनामस्तोत्रम्